गणेशाय नमः। श्रीगुरुभ्यो नमः। राष्ट्रीय संस्कृत संस्थानं नवदेहली। संस्कृतस्वाध्यायः प्रथमदीक्षा सम्भाषणम्। संस्कृतसम्भाषणम्। शिल्पा: भोः, भवान् सङ्गणकज्ञानं कुतः प्राप्तवान्? नरेन्द्रः: अहम् अमेरिकायां सङ्गणकज्ञानं प्राप्तवान्। भवान् किमर्थं भारतम् आगतवान्? भवतः जननीजनकौ कुत्र स्तः? नरेन्द्रः: मम जननीजनकौ अमेरिकादेशे स्तः। अहं संस्कृतशास्त्राणाम् अध्ययनार्थं भारतम् आगतवान्। तत्रापि संस्कृतशास्त्राध्ययनाय प्रथमं संस्कृतसम्भाषणं ज्ञातुमिच्छामि। भवती किम् अधीतवती? शिल्पा: अहं संस्कृतसाहित्यम् अधीतवती। संस्कृते स्नातकोत्तरपदवीमपि प्राप्तवती। अधुना शोधकार्यमपि करोमि। नरेन्द्रः: भवती अत्र कति वर्षेभ्यः कार्यं करोति? शिल्पा: अहं 13 वर्षेभ्यः संस्कृतप्रचारकार्यं करोमि। नरेन्द्रः: अत्र संस्कृताध्ययनाय बहुभ्यः प्रदेशेभ्यः जनाः आगच्छन्ति किम्? शिल्पा: संस्कृताध्ययनाय विदेशेभ्यः अपि प्रतिवर्षम् आगच्छन्ति, तिष्ठन्ति, पठन्ति च। नरेन्द्रः: ते अत्र आगत्य कथम् अध्ययनं कुर्वन्ति? ते अत्र आगत्य पठन्ति, किन्तु मन्दगत्या शिक्षणं भवति, यतः ते शीघ्रम् उच्चारयितुं न शक्नुवन्ति। किन्तु मासचतुष्टयं वा स्थित्वा सम्यक् ज्ञात्वा गच्छन्ति। अत्रत्येन संस्कृतवातावरणेन अत्यन्तं प्रभाविताः भवन्ति। नरेन्द्रः: अहं बहून् विषयान् ज्ञातवान्, धन्यवादः। अहमपि संस्कृतसम्भाषणाभ्यासद्वारा संस्कृतशास्त्राणाम् अध्ययनार्थं परिश्रमं करिष्यामि। धन्योऽस्मि। स्वस्ति।